अयं मुहूर्तस्मुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यताफलसिद्धिरस्तु। ॐ यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलः तयोः सुन्दरनात्मसां सर्वदा जयमङ्गलम्। अद्य पूर्वसङ्कल्पप्रकारेण श्रीमान् श्रीमतः ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः भगवते नमः त्रिविक्रमाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरजनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः पुरुषोत्तमाय नमः नारदाय नमः नारसिंहाय नमः अच्युताय नमः अद्यपूर्व संकल्प प्रकारेण श्रीमान श्रीमते जमानस्याय गोत्रोद्भवत्याः अच्युत गोत्रोद्भवत्याः ओम आश्लेष नक्षत्रजातस्याः कर्कटक राजातस्याः ओम मल्लु भट्टि विक्रमार्क नामदेव ध्रुवज्ञाः ज्येष्ठा नक्षत्रजातस्याहं वृश्चिकराजातस्यायाम् अथ यजमानस्य सपरिवारस्य शतभिषा नक्षत्रजातस्याः कुम्भराजातस्याः सूर्यविक्रमादित्यनामदेवत्य तद्धर्वज्ञाः साक्षी नामदेवत्याः शतभिषा नक्षत्रजातस्याः कुम्भराजातस्यायां सहेन्द्र विक्रमादित्यनामदेवत्याः अथ यजमानस्य क्षेमस्थैर्य धैर्य विजय वीर्य अभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विधार्थ फलपुरुषार्थ सिद्ध्यर्थं महंगाళి महासरस्वती महालक्ष्मी संपूर्णानुग्रह कटाक्ष फलप्रदादिद्वारा जमानस्य राजश्यामल देवता संपूर्ण अनुग्रह कटाक्ष फल सिद्धिर्थ निर्विघ्नेन फलसमाप्त्यर्थं महागणपति प्रार्थना पूर्वक नमस्कार पर्याद वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणपति देवताभ्यो नमः ओम महंगाళి महासरस्वती महालक्ष्मी देवताभ्यो नमः जातवेद सरपरले दुर्गाणि विश्वानावे वसन्तं दुर्गादिति रामक्रियवनामसलात्कलन्ति वैरोचरी कर्मप्रेषुतां दुर्गां देवीं नमः प्रवते सुधरदिनरसे नमः अग्ने त्वं पालयानभ्यो अस्मान् वस्तिभिरेदु दुर्गाणि विश्वा पूर्च पृथ्वी बहुलान भुर्वी भवातोगा यद लक्ष्मीं क्षीरसमुद्रां श्रीरङ्गदामेश्वरी भूत समस्त देववनितां लोकैकदेवाङ्कुरां महंगाళి महासरस्वती महालक्ष्मी देवताभ्यो नमो नमः महंगाళి महासरस्वती महालक्ष्मी देवताभ्यो नमो नमः आनन्दमङ्गलवाणीराज दीपं नन्दजयामि हरि ओम सर्वमङ्गलमाङ्गल्ये शुद्धाजवलीयं समर्पयामि नमस्करोमि अक्षां धारयामि शुद्धाजवलीयं समर्पयामि नमस्करोमि कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओम महंगाళి महासरस्वती महालक्ष्मी अनुग्रह कटाक्ष फल प्रसादिद्वारा मनोवांछा फलप्रसाद सिद्धिरस्तु ओम भद्रं कर्णेभिश्रृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुतान्तस्तनोभिः विषेमदेवयितं यदायुः स्वस्तिरैन्द्रो वृषभाः स्वस्तिरपूषा विश्ववेदाः स्वस्तिरस्तार्क्ष्योरिष्टवेदिः स्वस्ति नो बृहस्पतिर्ददातु ओम शांति शांति शतमानं भवति शताय पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति राजश्यामलादेवी अनुग्रह प्रसादित सकल कार्य दिग्विजय प्राप्ति सिद्धिरस्तु विजय प्राप्तिरस्तु तदास्तु जगन వెనకరా జగన్ వెనకరా
ఇదే తర్వాత తీసుకుంటాను తర్వాత తీసుకుంటాను. ఓకే అని వెనక జగన్ వెనకరా, జగన్ లాంగ్ వస్తారా వెనకరా.